संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहं संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरं वन्दे भारतमातरं। सर्वेभ्यः नमस्कारः, शुभमध्याह्नं। दिनद्वयात्मक संस्कृतभारत्याः कार्यकर्तॄणां प्रान्तसम्मेलने वयं सर्वेपि समुपस्थिताः। सम्मेलनं किमर्थं? सम्मेलनं नाम किं? सम्मेलनं किमर्थं? सम्मेलनं आवश्यकता अस्ति वा? मध्ये मध्ये एकवारं मिलामः चेत् उत्तमं भवति। प्रदर्शनम् आवश्यकं, शक्ति प्रदर्शनं, पाण्डित्य प्रदर्शनमिति न, परन्तु शक्ति प्रदर्शनं भवेदेव। अन्यथा अस्माकं देशः उत्तमः, अस्माकं धर्मः उत्तमः विशिष्टः, अस्माकं संस्कृतिः विशिष्टा उत्तमा इति वयं वदन्तः भवामः। जनाः किञ्चित् शृण्वन्ति, पर्याप्तं, तावदेव। कदाचित् कश्चन महोदयः वेदिकायां संस्कृतभाषायाः विषये, संस्कृतभाषा दैवभाषा, अमरवाणी, मधुरा भाषा, सरसा भाषा, सरला भाषा एवं वदन् आसीत्। संस्कृते वेदाः सन्ति, वेदाङ्गानि सन्ति, षडङ्गाः अथवा अष्टादश पुराणानि इति वैभवं वदन् आसीत्। सपदि एकः उत्थाय उक्तवान्, स्टाप् प्रैसिङ्ग्, स्टार्ट् स्पीकिङ्ग् इति। स्वभाषायां बहवः अत्र विद्यमानाः वयमेव न, अन्यजनान् आह्वयामः, संस्कृतभाषाविषये वदतु इति वदामः चेत् ते वदन्ति वा न वा? तस्य वैभवं। परन्तु संस्कृतविषये वदामः वा, संस्कृतं वदामः वा? वदन्तु। जनानां पुरतः कथं विश्वासः भवति? संस्कृतविषये वदामः, प्रयोजनं न भवति। बहुकालतः, शतेभ्यः वर्षेभ्यः अस्माकं का स्थितिः इत्युक्ते भारतस्य वैभवं, संस्कृतस्य वैभवम् इत्येव चिन्तनमासीत्। कदाचित् अहं बहुषु प्रसङ्गेषु अहं वदामि, एवं एकः वने गच्छति, अकस्मात् व्याघ्रः पुरतः आगच्छति, तर्हि एषः व्याघ्राय किं दर्शितवान्? गन् लैसेन्स् दर्शितवान्। व्याघ्रं दर्शितवान्, पेद्दपुलिकी చూపించాడు, मम समीपे गन् लैसेन्स् अस्ति इति। गन् लैसेन्स् दर्शयति चेत् व्याघ्रः तिष्ठति वा, बिभेति वा? नास्ति, भयं न प्राप्नोति। अतः गन् दर्शनीयम्। अतः केवलं संस्कृतवैशिष्ट्यम् अथवा संस्थायाः वैशिष्ट्यं, भाषायाः वैशिष्ट्यं, धर्मस्य वैशिष्ट्यं, संस्कृतेः वैशिष्ट्यं वदन्तः भवामः। कति वर्षेभ्यः वदन्तः स्मः। न, मध्ये मध्ये एतादृशमेलनं भवेत्, सम्मेलनं भवेत्, कार्यकर्तॄणां परस्परं प्रेरणा भवेत्, आनन्दः भवेत्। कारणं किम्? अत्र एकविधजनाः एव न आगतवन्तः, तत् स्मर्तव्यं। केवलं शिक्षकाः न, केवलं पुरुषाः न, केवलं महिलाः, केवलं छात्राः, केवलं संस्कृतपण्डिताः नास्ति। संस्कृतभारती समाज संस्था अस्ति, सामाजिक संस्था अस्ति। संस्कृतभारती न तु संस्कृतज्ञानां संस्था, संस्कृतशिक्षकाणां, संस्कृतपण्डितानां, संस्कृतछात्राणां संस्था नास्ति। सामाजिक संस्था, सामाजिकी संस्था। नाम अत्र सर्वविधजनाः भवन्ति। पश्यन्तु, अहं बाल्यकालतः संस्कृताध्ययनं करोमि। प्रभाकरशर्मा महोदय, चन्द्रशेखरमहोदयः एवं अनेके अत्र विद्यमानेषु बहवः बाल्यतः संस्कृताध्ययनमेव कृतवन्तश्च। परन्तु केवलं तेषां संस्था नास्ति। अत्र आगतेषु बह्व्यः गृहिण्यः सन्ति। अत्र एका दन्तवैद्या अस्ति, सापि तत्र प्राध्यापिका अस्ति। एकः न्यायवादी अस्ति, एकः प्रमुखनेत्रवैद्यः अस्ति, एकः LIC योगक्षेमं वहाम्यहम् इति वदन् LIC मध्ये कार्यकर्ता अस्ति। व्यवसायं करोति, तादृशः अपि अस्ति। राजकीयक्षेत्रे कार्यं करोति, तादृशः अपि अस्ति। भिन्न भिन्न जनाः आगताः अत्र।
यः व्यवस्थायाम् अत्र सम्पूर्णदायित्वं स्वीकृतवान् सः तावत् गणिताध्यापकः अस्ति। पश्यन्तु, गणित अध्यापकः 25 वर्षेभ्यः तस्य वृत्तिः भिन्ना, तेषां वृत्तिः भिन्ना, परन्तु प्रवृत्तिः संस्कृतप्रचारः। अतः मध्ये एकः साक्षात् अस्माकं रवाणसौकर्यं, ये अस्माकं कार्यकर्तारः आगच्छन्ति गच्छन्ति तेषां व्यवस्थाविषये पश्यति। साक्षात् सब इन्स्पेक्टर्, असिस्टेण्ट् सब इन्स्पेक्टर् महोदय, लक्ष्मीनारायण महोदय, कावली सब इन्स्पेक्टर्, पश्यतु पूर्णतया अत्रैव स्थितः। एकसप्ताहतः एतदेव कार्यम्। अहम् एकस्य द्वयोः त्रयाणाम् उल्लेखं करोमि इति न, सर्वविधजनानां मेलनं, तेन अस्माकं प्रेरणा भवति। यदा अस्माकं क्षेत्रे वयं कार्यं कुर्वन्तः भवामः, अहम् एकः एव अथवा मया सह द्वित्राः सन्ति, वयं 10 जनाः प्रशिक्षणं प्राप्तवन्तः, 5 जनाः पाठयामः, एकः अध्यक्षः एकः कार्यदर्शी अस्ति, तावदेव। इवने किं दृष्टवन्तः, अतः वर्षे एकवारम् एतादृश मेलनं भवेदेव। तदर्थमेव अखिलभारतस्तरे योजना आसीत् जनपदसम्मेलनं। नाम जनपदं नाम जिल्ला इति। कति जिल्लाः सन्ति आन्ध्रप्रदेशे? 26 जनपदाः सन्ति, 26 जिल्लाः। अतः प्रत्येकं जनपदे सम्मेलनं भवेत्। गतवर्षे वयं बहुत्र दृष्टवन्तः, जनपदशः सम्मेलनं जातं, 100 जनाः, 150 जनाः, कुत्रचित् 200-300 जनाः अपि आगताः। अनन्तरवर्षे प्रान्तसम्मेलनम् इदानीं प्रचलति। आगामिवर्षे अखिलभारतीयम् अधिवेशनं भविष्यति। एवम् अस्माकं काचित् योजना। इदानीं तादृश वयं सम्मेलने स्मः, प्रान्तसम्मेलने। अद्यतन विषयः वर्तते आन्ध्रप्रदेशे संस्कृतभारती। संस्कृतभारती नाम अनन्तरम् आगतं 1994 संवत्सरं। तस्मिन् समये नामकरणं जातं। नाम आरम्भः तदा वा न, कार्यस्य आरम्भः 1929 वर्षे 1981 सम्भाषणशिबिरम्। आगच्छतु, उपविशतु, प्रतिदिनं घण्टाद्वयं, 10 दिनानि, मम नाम, भवतः नाम, भवत्याः नाम, अत्र तत्र कुत्र सर्वत्र एकत्र अन्यत्र अस्ति नास्ति आम् न, एवं 200 पदानि वयं जानीमः। पठामि, लिखामि, गच्छामि, आगच्छामि, उपविशामि, उत्तिष्ठामि, खादामि, पिबामि, पश्यामि, एवं 30-35 क्रियापदानि वयं जानीमः। तद्वारा वयं सम्भाषण शिबिर अनन्तरं साप्ताहिकमेलनम्, अनन्तरम् अनेके आयामाः आगताः। गतसत्रे वयं पत्रालये संस्कृतम् अत्रापि वर्तते, भवन्तः अनन्तरं पश्यन्तु। पत्रालये संस्कृतं, गीताशिक्षणकेन्द्रम्, एवं नैके आयामाः अत्र संस्कृतभारत्यां सन्ति। आन्ध्रप्रदेशस्य इदानीं संस्कृतभारत्याः भूत वर्तमान भविष्यत् विषये अर्धघण्टां यावत् वयं सर्वेपि मिलित्वा चिन्तयामः। आरम्भतः कार्ये अस्मि इति कारणेन अहं किञ्चित् वक्तुम् इच्छामि। 2080 वर्षे 82 यदा कार्यस्य आरम्भः बेङ्गलूरौ अभवत्, शृङ्गगिर्यां प्रथम कार्यक्रमः अभवत्। तत्रापि अस्माकं प्रान्ताध्यक्षः जन्नापट्ल चन्द्रशेखर महोदयस्य अग्रजः वासुदेवशास्त्रिणः गतवन्तः। अन्ये केचन रामकृष्णमाचार्याः, वेम्पटिकुटुम्बशास्त्रिणः, एवं केचन आसन्। 2080 वर्षे
1982 तिरुपति तदानीं राष्ट्रीय केंद्रीय संस्कृत विद्यापीठम् इदानीम् अस्ति सेंट्रल संस्कृत यूनिवर्सिटी तत् संस्कृत विद्यापीठम् आसीत् नाम तथा आसीत् तत्र संस्कृत प्रचार परिषत् इति नाम्ना कार्यस्य आरम्भः जातः तदानीमेव प्रथम संभाषण शिबिरमपि जातं भाग्यवशात् अहमपि तत्र भागं स्वीकृतवान् आसम् ततः आरभ्य अस्माकम् आन्ध्रप्रदेशे कार्यम् अस्ति नाम 1982 आन्ध्रप्रदेशे संस्कृतभारत्याः कार्यस्य आरम्भः जातः 81 आरम्भः अन्ते तदपि सपदि कर्णाटके प्रारम्भः अभवत् अनन्तरम् आन्ध्रप्रदेशे प्रारम्भः अभवत् तिरुपतौ अनन्तरं क्रमशः आन्ध्रप्रदेशे विजयवाड़ा गुंटूरु विशाखपट्टनम तिरुपति एवं सर्वत्र संभाषण शिबिराणि चालितानि अन्य कार्यं किमपि नास्ति जनाः ये संस्कृतेन संभाषणं कर्तुं न शक्नुवन्ति अथवा संभाषणं कर्तुं शक्यते वा एषा तु सा भाषा नास्ति जीवन्ती भाषा नास्ति व्यवहार भाषा नास्ति पंडितानां भाषा अस्ति इति चिन्तयन्तः ये जनाः सन्ति समाजे तादृशानां जनानामेव आधिक्यं वर्तते आधिक्यं नाम 90% जनानां विश्वासः एतत् केवलम् एकस्य वर्गस्य भाषा अतः तदानीम् आरभ्य वयं समाजे गतवन्तः भिन्न भिन्न स्थानेषु उक्तवान् खलु आरम्भे तिरुपति अनन्तरं विजयवाड़ा गुंटूरु तिरुपति एवं क्रमशः अन्यान्य प्रान्तेषु क्रमशः कार्यारम्भः जातः एवमेव विश्व संस्कृत प्रतिष्ठानम् इति एका संस्था अस्ति तत् संस्थाद्वयं वस्तुतः काशीतः एकं पाण्डिचेरीतः एकं ततः अपि केचन शिक्षकाः आगताः तेपि संभाषण शिबिराणि चालितवन्तः तदनन्तरम् आन्ध्रप्रदेशे 86 तमे वर्षे 1986 जनवरी मासस्य 2 दिनाङ्कतः आरभ्य 10 दिनात्मक प्रशिक्षण वर्गः अभवत् एतत् प्रथम प्रशिक्षण वर्गः आन्ध्रप्रदेशे 1986 तिरुपति मध्ये अभवत् 128 अथवा 100 के भागं स्वीकृतवन्तः न संस्कृत शिक्षकाः एव भागं स्वीकृतवन्तः संस्कृत छात्राः संस्कृत पंडिताः प्रभाकर शर्मा महोदय सदृशाः पंडिताः चंद्रशेखर महोदय सदृशाः संस्कृत शिक्षकाः मादृशाः संस्कृत छात्राः कारणम् अहं बीए पठन् आसम् अतः त्रिविधाः परन्तु सर्वे ते के संस्कृतज्ञाः एव तेषामेव प्रशिक्षणवर्गः समभवत् तिरुपतौ अभवत् ततः आरभ्य संपूर्ण प्रान्ततः आगताः अतः प्रान्ते सर्वत्र संभाषण शिबिराणाम् आरम्भः जातः एवं क्रमशः प्रचलन्ति स्म नाम तु 94 तमे वर्षे नामकरणम् अभवत् संस्कृत भारती इति अनन्तरं 89 तमे वर्षे कोवूर्म अनन्तरं 86 अभवत् 87 जिल्लेलमूडि मध्ये वर्गः अभवत् 88 तमे वर्षे काकिनाड मध्ये प्रशिक्षणवर्गः अभवत् अस्माकं प्रान्ते एव भिन्न भिन्न संस्कृतज्ञाः एव भागं स्वीकुर्वन्ति स्म 20 वर्षपर्यन्तं वयं सम्भाषणम् अन्यत् किमपि नास्ति आभारतं तदेव संस्कृत भारती इत्युक्ते मोदलपेट्टिन 81 నుంచి 27 दाका केवलं सम्भाषणं पठनं लेखनम् अनन्तरमेव आरब्धमासीत् आयामः अनन्तरमेव आरब्धः एवं रूपेण कार्यस्य आरम्भः क्रमशः एवं अत्र पश्यामः चेत् हिन्दूपुरतः आरभ्य इच्छापुरपर्यन्तम् अनन्तरं मदनपल्ली तत्रापि एवं संपूर्ण प्रान्ते आन्ध्रप्रान्तस्य का स्थितिः इत्युक्ते पूर्व आन्ध्र पश्चिम आन्ध्र इति द्वयम् आसीत् पूर्व आन्ध्रप्रदेशः पश्चिम आन्ध्रप्रदेशः पूर्व आन्ध्रप्रदेशे 11 जनपदाः आसन् वयं जानीमः रायलसीमा चत्वारः जनपदाः कोस्ता कति जनपदाः 9 तर्हि आरम्भे खम्मं तत्र आसीत् रायलसीमा अत्र पश्चिमान्ध्रे आसीत् एवं रूपेण 11 जनपदाः अस्माकम् आसन् 11 जनपदेषु अस्माकं कार्यस्य आरम्भः 2000 एव समाप्तं नाम तावत्पर्यन्तं वयं सर्वत्र गत्वा
सर्वजनपदेषु प्रवासं कृत्वा पर्यटनं कृत्वा जनान् मिलित्वा जनानां सम्पर्कं कृत्वा तत्र कोऽपि एकः गच्छति स्म। आरम्भे अस्माकं गिरिधरः इति कश्चन तिरुपति ओरियेण्टल् कलाशाला छात्रः, सः BA अनन्तरं 6 वर्षाणि यावत् विशाखपट्टणे पूर्णकालिकरूपेण आसीत्। सः अपि शिबिराणि चालितवान्। अन्यः कश्चन मुरलीकृष्णन्, सः अपि शिबिराणि चालितवान्। एवं शिबिराणि चालितवन्तः सर्वत्र। वयमपि प्रतिमासम् एकं शिबिरम् एवं रूपेण आन्ध्रप्रदेशे तादृशः जनपदः 2000 वर्ष अनन्तरं 2000 संवत्सराणि तादृश एकः जनपदः नास्ति यत्र संस्कृतभारत्याः कार्यं नास्ति इति। तत् अस्माभिः अवगन्तव्यम्। 99तमे वर्षे कोवूरु मध्ये प्रशिक्षणवर्गः अभवत्। 150 जनाः, 150 जनाः आगताः। ज्येष्ठः अपि यः प्रमुखः अस्ति चमुकृष्णशास्त्री महोदयः साक्षात् 10 दिनानि स्थित्वा पाठितवान् आसीत्। कोवूरु वाड्रेव जोगायम वेदसंस्कृतकलाशालायाम् अभवत्। 2000तमे वर्षे GR स्वामीजी आश्रमे अभवत्। तदानीम् एकं तु शिक्षकाः बाह्यतः आगच्छन्ति स्म। शिक्षकाः नाम प्रशिक्षकाः, टीचर्स्, केचन अस्मदीयाः केचन, परन्तु अधिकतया कृष्णशास्त्री महोदयः, विश्वास महोदयः, जनार्दन हेगडे महोदयः, नागरत्ना भगिनी एवं बाह्यतः आगत्य पाठयन्ति स्म। 2000 एकोत्तर 2001 अखिलभारतस्तरे एकः प्रयोगः कृतः। 21 రోజుల प्रशिक्षणवर्ग। किञ्चित् अवगच्छन्तु, भूतकालस्य विषयः अपि अस्माभिः ज्ञातव्यः इति कारणेन अहं वदन् अस्मि। 2001 काकिनाड मध्ये कश्चन कार्यक्रमः अभवत्। राजमण्ड्री मध्ये 15 दिनात्मकवर्गः अभवत् दक्षिणभारतदेशस्य। 2002 मध्ये काकिनाड 21 दिनात्मकम् अभवत्। आरम्भे 10 दिनानि प्रशिक्षणवर्गः, तदनन्तरम् एकदिनम्, 11 दिने सिद्धता, तदनन्तरं पुनः एतैः एव गत्वा काकिनाड मध्ये भिन्नभिन्नप्रान्तेषु सम्भाषणशिबिराणां चालनम्। అందరికీ అర్థమైందమ్మా? 21 రోజులు ప్రశిక్షణ వర్గ, 10 రోజులు ప్రశిక్షణ వర్గంలో పాల్గొని ట్రైనింగ్ ప్రశిక్షణ అయిపోయిన తర్వాత ఒక రోజు శిక్షకుల సిద్ధత, తర్వాత 10 రోజులు కూడా కాకినాడలో 62 శిబిరాలు, 62 స్థానేషు సంభాషణ శిబిరాణం చాలనం అభవత్. తదనంతరం త్రియుత్తర 2003 ఉప్పల్ హైదరాబాద్ मध्ये ప్రాంతద్వయస్య नाम సంపూర్ణ ఆంధ్ర ప్రాంతస్య कश्चन वर्गः अभवत्. 2004 कश्चन टर्निंग पॉइंट इति वदन्ति खलु, अस्माकं प्रान्तस्य वैशिष्ट्यं 2004 तः अभवत्. तत्र किम् इत्युक्ते कृष्णाजनपदे पेदमुत्तेवी इति एकः आश्रमः अस्ति. एवमेव भवति, उत्तमवातावरणं, देवालयपरिसरः, अनन्तरं बहुविधजनाः. तत्र 124 जनाः भागं स्वीकृतवन्तः. तदारभ्य बाह्यतः शिक्षकाः न सन्ति, अस्माकं प्रान्तस्यैव शिक्षकाः. इत्युक्ते वयम् आरम्भतः कार्ये स्मः, क्रमशः अस्माकं वर्गं वयमेव चालयितुं समर्थाः अभवामः. 2004 సంవత్సరం నుంచి మన ప్రశిక్షణ వర్గ ప్రముఖ పాలక్ అధికారి వర్గకార్యవాహ వర్గ అనంతరం ये विषयाः तत्र बोधनीयाः पाठनीयाः ते सर्वे आन्ध्रप्रान्तसम्बद्धशिक्षकाः एव पाठयन्ति स्म. तदनन्तरं 15 दिनात्मकवर्गः भाष्यं पाठशालायां गुण्टूरु मध्ये अभवत्. तदनन्तरं वैशिष्ट्यं नाम विद्याभारत्याः शिक्षकाः आगताः 26 आहत्य 226 जनाः भीमवरं भारतीय विद्याभवने उत्तमतया अत्युत्तमतया शिबिरम् अभवत्, प्रशिक्षणवर्गः अभवत्. अनन्तरं 2007 नेल्लूरु मध्ये अभवत्. एवम् अनन्तरं तणुकु, पिठापुरं, भिन्नभिन्नप्रान्तेषु अहं सर्वं वक्तुं शक्नोमि, परन्तु समयाभावः वर्तते. भूतकाले एव भवामः वयं, तर्हि कष्टं भवति इति धिया तत्र स्थगयामि. एवं प्रतिवर्षं वयं प्रशिक्षणवर्गं चालयन्तः एव स्मः. आहत्य विषयः कः इत्युक्ते, आरम्भे जानीमः वयं भारते यथा काश्यां वैशिष्ट्यमस्ति पण्डितानाम्, एवमेव कृष्णा गोदावरी अन्यत्रापि बहवः पंडिताः सन्ति, वयं जानीमः. विजयनगरे भवतु, अनन्तपुरे भवतु, सर्वत्र प्रान्ते सर्वत्र संस्कृतवातावरणमस्ति. विशिष्य 70 वर्षेभ्यः पत्रालय संस्कृतं
आन्ध्रप्रदेशे एव प्राचलत्। विश्वहिन्दुपरिषदः आध्वर्यवे श्री उपदर्श वेङ्कटकृष्णय्य महोदय द्वारा पत्रालय संस्कृतं जानन्ति भवन्तः। अत्र विद्यमानेषु गुच्छालु इति बहवः स्वीकृतवन्तः। फ्री उचितरूपेण एव कार्यस्य आरम्भः जातः। तदानीं संस्कृत आन्दोलनस्य आरम्भः न जातः। शास्त्री महोदय आगत्य स्वीकृत्य गतवान्। तदानीं सौकर्यं नासीत्। सः तिरुपतितः बेङ्गळूरु सैकल् यानेन गतवान्, धनं नास्ति। तदानीं तत्र गत्वा ज्येष्ठैः सह वार्तालापं कृत्वा एवम् आसीत्। प्रभाकरशर्मा महोदय तदानीम् आरभ्य व्रतं संस्कृतेन एव भाषणं करणीयमिति। अन्ये केचन पण्डिताः स्वगृहे 2 वा भवतु 3 वा भवतु 4 भवन्तु, इर्रेस्पेक्टिव् आफ् नम्बर्, संख्या कापि भवतु, एकः आगच्छेत्, परन्तु अहं मम गृहे शास्त्रं पाठयामि, संस्कृतपाठनं करोमि, अमरकोशशिक्षणं, रघुवंशशिक्षणं, शब्दानां पाठनम्। एवम् आन्ध्रप्रदेशे बहुकालतः शतशः वर्षेभ्यः वर्षेभ्यः संस्कृतकार्यं प्रचलति, नाम शिक्षणं प्रचलति। परन्तु सामाजिकप्रचारः संस्कृतभारतीद्वारा वयं साधितवन्तः। 2004 शिक्षकाणां निर्माणं जातं। ततः आरभ्य प्रतिवर्षं प्रशिक्षणवर्गः। यथा यथा अखिलभारतस्तरे योजना भवति, योजनानुगुणं 100% कार्याणि वयं कुर्मः इति निश्चयः स्वीकृतः अस्माभिः। अवगतं वा? अखिलभारतस्तरे योजना भवति, एवं भवतु एवं भवतु इति। वयं तदानीम् आरभ्य निर्णयं कृतवन्तः, किमपि वा भवतु आन्ध्रप्रदेशे एवं करणीयम्। उदाहरणार्थं जनपदसम्मेलनानि एवम् अभवत्। एकस्मिन् जनपदे उदाहरणार्थं प्राग् गोदावरी जनपदसम्मेलनम् अहं साक्षात् अनुभूतवान्। अहमेव 3-4 गतवान्। प्रातः 4 वादने स्नानं कृत्वा द्विचक्रिकां स्वीकृत्य प्रस्थानं कुर्मः, तर्हि रात्रौ 11 वादनपर्यन्तम् अटनमेव। 18 ग्रामाः, अनन्तरं 12 ग्रामाः एकस्मिन् दिने। अतः आहत्य 50 गुण्टूरु, कृष्णा जिल्ला, गुण्टूरु जिल्ला, प्रकाशं जिल्लापि अहम् इदानीमपि स्मरामि। बहुत्र सर्वेषां सम्पर्कं कृत्वा बहुभ्यः प्रान्तेभ्यः आगच्छन्ति। इदानीम् उदाहरणार्थम् अत्र वयं 100 जनाः स्मः। किम् एकस्य जनपदस्य वा? न। अतः अधिकसंख्या अधिकस्थानेभ्यः इति भवेत्। विजयवाटिकायां कार्यक्रमः भवति, 100 जनाः आगताः, 80 जनाः विजयवाडा, गुण्टूरुतः 18 जनाः, तिरुपतितः 2। उचितं वा? उत्तमं वा? प्रान्ते कार्यम् उत्तमम् अस्ति वा? विजयवाटिकायां कार्यम् उत्तमम् अस्ति वा? अतः प्रान्तसम्मेलनम् इत्युक्ते प्रान्तस्तरे विद्यमान सर्वेभ्यः जनपदेभ्यः कार्यकर्तारः आगच्छेयुः, तथा प्रयत्नं कृतवन्तः। अतः जनपदसम्मेलनसन्दर्भे वयं कार्यकर्तारः अपि एवं ग्रामाणां पर्यटनं कृतवन्तः, प्रवासं कृतवन्तः, सम्पर्कं कृतवन्तः, साधितवन्तः सर्वत्र। अतः जनपदसम्मेलनं विजयवाटिकायां 2 वारं, गुण्टूरु मध्ये 2 वारं, जिल्लल्लमूडि मध्ये करोना समयेपि प्रान्तसम्मेलनम् अभवत्। कति जनाः भागं स्वीकृतवन्तः? एकवारं हस्तम् उपरि कुर्वन्तु। जिल्लल्लमूडि 2022 डिसेम्बर् मासस्य 24, 25, 26 जिल्लल्लमूडि मध्ये प्रान्तसम्मेलने भागं स्वीकृतवन्तः। कृपया हस्तम् उपरि कुर्वन्तु। इतोपि सन्ति जनाः हस्तं न उपरि कुर्वन्ति, सा एव समस्या। 1 2 3 4 5 6 7 8 9 10 11 12 13 अस्ति। तत्रापि केचन सन्ति। तदानीमपि 60 जनाः आगताः। करोना समयः 21 डिसेम्बर्। कथं? तदनन्तरं वयम् अत्र पुनः मिलितवन्तः। अतः आहत्य सम्मेलनानां विषये एवमेव कार्यकर्तॄणां कार्यकरणे उत्साहः भवति, परन्तु कार्यं किं, कार्यक्रमः नाम कः, कार्यकर्ता तस्य लक्षणानि, अनन्तरम् अग्रे कथं गन्तव्यं, प्रवासः कथं करणीयः, गोष्ठी नाम किं, गोष्ठ्यां किं करणीयं, भवान् गच्छतु इत्युक्ते ग्रामं गच्छामि, परन्तु तत्र किं करणीयम्। अतः एतदर्थम् अभ्यासवर्गः इति भवति, कार्यकर्तॄणाम् अभ्यासवर्गः। आरम्भकाले दिनत्रयात्मक अभ्यासवर्गः भवति स्म, प्रान्तस्तरे भवति स्म, तदनन्तरं विभागस्तरे, तदनन्तरं जनपदस्तरेपि वयं चालितवन्तः। अतः एवम् अभ्यासवर्गाः चालिताः आन्ध्रप्रदेशे। कार्यं सामान्यं नास्ति, अहं प्रशंसां न करोमि, परन्तु तत्र वयं कृतवन्तः
कार्यम् आसीत् इति कारणेनैव अहम् एतत् सर्वं यत् जातं तदेव वदन्नस्मि अहम् अधिकं किमपि न वदामि यत् जातं तत् प्रत्यक्षमस्ति तत् चित्राणि सन्ति अनन्तरं ज्येष्ठाः आगतवन्तः कार्यमपि आसीत् बहुषु ग्रामेषु 13,000 ग्रामाः इदानीम् आन्ध्रप्रदेशे सन्ति 26 जनपदाः पूर्वं तावत् 13 आसन् इदानीं वर्धिताः आन्ध्रप्रदेशपक्षतः वयमपि अंगीकृतवन्तः संस्कृतभारतीद्वारा अपि 26 जनपदाः सन्ति तर्हि एवं सम्भाषणशिबिराणि सहस्राधिकशिबिराणि जातानि इतोपि वैशिष्ट्यं वक्तव्यं चेत् भूतकाले 2006 षडुत्तर-द्विसहस्रतमे वर्षे राष्ट्रीय स्वयंसेवक संघस्य द्वितीय सरसंघचालकः परमपूज्य श्री गुरुजी महोदयस्य शतजयन्तितमवर्षः अतः तस्मिन् सन्दर्भे अष्टोत्तरशत शिबिर अभियानं विजयवाटिकायाम् अभवत् केचन अन्यप्रान्तेभ्यः अपि शिक्षकाः आगताः एकशत शिबिराणि अभवन् गुण्टूरु मध्येपि शिबिर अभियानम् अभवत् राजमहेन्द्रवरे शिबिर अभियानम् अभवत् काकिनाड मध्ये शिबिर अभियानम् अभवत् नाम एकस्मिन् दिने एव बहुत्र शिबिराणि आरम्भं कुर्मः समारोपः सामूहिकरूपेण एवमपि कार्यक्रमः अभवत् सम्भाषणशिबिराणि सामूहिकसम्भाषणशिबिराणाम् अभियानम् एवमेव अभ्यासवर्गाः प्रशिक्षणवर्गाः पञ्चदिनात्मकभाषाबोधनवर्गाः भवन्ति स्म इदानीं नास्ति इदानीं प्रबोधनवर्गाः इति 7 दिनात्मकप्रबोधनवर्गाः हिन्दुपुरे अपि कार्यक्रमः अभवत् प्रशिक्षणवर्गः अभवत् 2017 124 जनाः आगतवन्तः बहु उत्तमतया अखिलभारतसङ्घटनमन्त्री अपि आगतवान् तदानीन्तन वैस् चान्सलर् मुरलीधर शर्मा महोदय अपि आगतवान् आसीत् मार्गदर्शनं लब्धम् एवं हिन्दुपुरे अनन्तरं विजयनगरे अभवत् विशाखपट्टने द्विवारं प्रशिक्षणवर्गः अभवत् बहुत्र तिरुपतौ प्रशिक्षणवर्गः नैकवारम् अभवत् विजयवाटिकायाम् अभवत् गुण्टूरु मध्ये अभवत् अतः आहत्य सम्पूर्ण आन्ध्रप्रदेशे कार्यं यथा अखिलभारत आदेशः आसीत् तथैव वयं कुर्वन्तः स्मः कार्यम् अभवत् परन्तु एतेन पर्याप्तं वा अमुं कालांशं गतवैभवेन समापयामः वा वर्तमानस्थितिः का एवं किञ्चित् पृष्ठतः चिन्तयामः चेत् सम्पूर्ण प्रान्ते सर्वजनपदेषु प्रवासः भवति स्म कार्यकर्तारः सन्ति कार्याणि कार्यक्रमाश्च भवन्ति स्म परन्तु वर्तमाने वयं चिन्तयामः चेत् करोना एव कारणमिति कृपया मा चिन्तयन्तु अहं बहुत्र वदन्नस्मि उत्तरभारतं गच्छामि चेत् मम प्रवासे तदेव करोना अपि अस्माकम् उपदेशः कुछ करोना करोना किम् उपदिशति मौनं तिष्ठतु गृहे तिष्ठतु भर्जिकं खादतु इति न अथवा आन्लैन् माध्यमेन पाठयति इति न कुछ करोना करोना कुछ करोना अतः करोना समये अपि वयम् आन्लैन् द्वारा पाठितवन्तः परन्तु आन्लैन् सम्भाषणशिबिरं न भवति न भविष्यति सम्भाषणशिबिरं नाम प्रत्यक्षम् आन्लैन् द्वारा पाठयति चेत् सम्भाषणवर्गः तत् गणना न भवति अतः आन्लैन् विरोधी नास्मि अहं स कालः गतः करोना कालः गतः इदानीं वयं प्रेरणां किमर्थं प्राप्नुमः कियत् मूल्यं धनं दत्त्वा स्वव्ययं कृत्वा दिनद्वयम् अत्र कथमस्ति गृहे तल्पः उत्तमतल्पः शीतलवायुः यथेच्छं स्थातुं शक्नुमः दिनद्वयम् अत्र कथं तिष्ठामः वयम् अत्र यथा व्यवस्थानुगुणं वयं तिष्ठामः तर्हि किमर्थम् आगतवन्तः प्रेरणा भवति एतस्य प्रेरणा आधारेणेव वयं कार्यम् अग्रे नयामः अतः वयम् अत्र आगतवन्तः अतः आन्लैन् विरोधी नास्मि आवश्यकतानुगुणम् एकत्र द्वयोः त्रयाणां तद् भवति चेत् चिन्ता नास्ति परन्तु प्रत्यक्षं वयम् आनयामः वर्तमाने आन्ध्रप्रदेशे किञ्चित् तत्र मैनस् पायिण्ट् अस्ति तत्र अंशः अस्माभिः अवधेयः मम अवकाशः अस्ति अहं मम गृहस्य पार्श्वे समीपे देवालये मण्डपे अथवा विद्यालये कुत्रचित् गृहे 20 जनाः उपवेष्टुं शक्नुवन्ति तादृश स्थाने अहं 10 जनेभ्यः 15 जनेभ्यः बालकेभ्यः पाठयामि प्रत्यक्षं पाठयामि इति एकः विषयः वर्तमानस्थितौ अस्माभिः परिवर्तनीय अंशः
आन्लैन् भवति केषाञ्चन जनानां कृते, परन्तु मम कार्यं तु प्रत्यक्षमेव इति अस्माभिः सर्वैरपि निश्चयः करणीयः। कथं करणीयं, जनाः आगच्छन्ति वा न वा इति विषयः अन्यः, तत् अवश्यम् आगमिष्यन्ति, तत् कथम् आगमिष्यन्ति इति विषयः अत्र अवकाशः नास्ति समयाभावात्, अग्रे गच्छामः। आरम्भे यदा सम्भाषणशिबिरस्य नियमं कृतवन्तः 10 दिनानि घण्टाद्वयं, तत् केवलं ज्येष्ठानाम् एव, नाम अबोव 13 इयर्स्। बट वाट् अबौट् बिलो 13 इयर्स्, बालानां का स्थितिः? अतः एकः आयामः अस्ति बालकेन्द्रं। बालकेन्द्रे किं भवति, वयं तत्र सम्पूर्णतया चित्तिचरणप्रयोगः, विशेषणविशेष्यप्रयोगः, अव्ययपदानि, एतत् सर्वं वयं बालानां वक्तुं न शक्नुमः। अतः बालेभ्यः किं रोचते? गीतानि, कथाः, क्रीडाः, श्लोकादिकम्, एतत् सर्वमपि मिलित्वा 7 अंशाः भवन्ति। योगासनं, प्राणायामः अथवा श्लोकाः, कथाः, क्रीडाः, भिन्नभिन्नमाध्यमाः सन्ति, तेषां द्वारा बालकेन्द्राणि चलामः। इदानीं भारतमेव न 30 विदेशेषु अपि कार्यं प्रचलति, तत्र सर्वत्रापि बालकेन्द्रं चलति। बालकेन्द्रं तु आन्ध्रप्रदेशे, सम्पूर्णभारते आन्ध्रप्रदेशस्य वैशिष्ट्यम्, अधिकबालकेन्द्राणि चलन्ति। 118 तावदेव 118 वा 8,100 बालकेन्द्राणि चलन्ति। तदपि माध्यमः न संस्कृतमाध्यमः एव, प्रत्यक्षमाध्यमं, नाम आन्लैन् नास्ति नास्ति नास्ति, इतः परमपि न भविष्यति। आन्लैन् बालकेन्द्रम् इति न वदन्ति अपि, करोना कालः भिन्नः, परन्तु इदानीं सा स्थितिः। अतः वर्तमानस्थितौ कार्यकर्तारः बहवः, नाम 40 पत्रालयकेन्द्राणि चलन्ति, 18,100 बालकेन्द्राणि चलन्ति, 10 गीताशिक्षणकेन्द्राणि चलन्ति, साप्ताहिकमेलनानि अपि चलन्ति, परन्तु अङ्गुलिगणनीयाः एव। कार्याणि वयं श्रुतवन्तः, साप्ताहिकमेलनम्, एतत् सर्वमपि। अतः तस्य विषये किञ्चित् ध्यानं दातव्यम् अस्माभिः। वर्तमानस्थितौ आन्ध्रप्रदेशे बहवः प्रशिक्षिताः सन्ति। अहम् आरम्भे उक्तवान् 100 जनाः गताः, 120 जनाः गताः, 220 जनाः गताः, एवम् आहत्य पश्यामः 2,000 जनाः शिक्षिताः। ఆంధ్రప్రదేశ్లో 2,000 మందికి పైగా ప్రశిక్షణ ఇచ్చాం, నామ ట్రైనింగ్ ప్రాప్తవంతः। तर्हि ट्रैनिंग प्राप्य किं कुर्वन्ति भो? बीएड प्राप्त्यनन्तरं किं कुर्वन्ति? बहिः बीएड समापयामः शिक्षाशास्त्री, अनन्तरं किं भवति? बोधनं। तर्हि 2,000, तत्र केचन मृताः, नाम क्षम्यतां, केचन ग्रामान्तरं गतवन्तः, प्रदेशान्तरं गतवन्तः। अस्तु, नाम 1,000 जनान् त्यजामः, सम्पर्के न सन्ति, परन्तु 1,000 जनाः सन्ति। अथवा इतोपि अधः आगच्छामः, 500 प्रशिक्षिताः सन्ति। 500 प्रशिक्षिताः अपि अस्मिन् पवित्रे दिने, सम्मेलनदिने, सम्मेलनस्थाने, पवित्र आश्रमे राजमातुः आशीर्वादबलेन सङ्कल्पं स्वीकुर्मः वा? अहं प्रशिक्षणं प्राप्तवान्, मम जीवने अहम् एतत् न त्यजामि, सम्भाषणशिबिरं चालयामि एव। शक्यते मासे एकवारं, मासद्वये एकवारं, वर्षे द्वयम्, अन्तिमं शक्यते चेत् न, निश्चयेन वर्षे एकं सम्भाषणशिबिरम् एतत् स्वीकुर्मः वा? ఇది తీసుకున్నావా? ప్రశిక్షణ పొందిన వాళ్ళందరూ సంవత్సరానికి ఒక్క శిబిరం నడపాలి. कति जनाः स्मः? हम गणना उक्तवान् 2000 तः कियत् आगतवान्? 500, 500। तर्हि आन्ध्रप्रदेशप्रान्ते यदि 500 जनाः वर्षे एकमेव शिबिरं चालयन्ति, तर्हि कति शिबिराणि भवन्ति वर्षे? 500 शिबिराणि। अहम् अत्यन्तलज्जया संकोचेन वदन् अस्मि, 50 शिबिराणि अपि न भवन्ति। एषः अस्माभिः अत्र सर्वेषां सम्मेलनं नास्ति। केषां सम्मेलनमस्ति? प्रान्तसम्मेलनं केषाम् अस्ति? कार्यकर्तॄणां सम्मेलनम् अस्ति। ये जानन्ति उत्तरं किञ्चित् उच्चैः वदन्। कार्यकर्तॄणाम्, अतः कार्यकर्तॄणां पुरतः वयम् एवं वक्तुं शक्नुमः इति धिया अहं वदन् अस्मि। 50 शिबिराणि अपि न भवन्ति। समाजः न सहते।
अनन्तरकाले समाजः पृच्छति मम ज्येष्ठाः मम पिता माता अथवा वयमपि वदामः खलु मम कृते किं दत्तवान् इति यदि इतिहासं न बोधयामः तर्हि अनन्तरस्तरजनाः कथं वा जानन्ति अतः समाजः इच्छति समाजे विद्यमानाः जनाः वयम् आगन्तुम् इच्छामः पठितुम् इच्छामः प्रतिदिनम् आगन्तुम् इच्छामः पत्रालये संस्कृतं सप्ताहे एकवारं पाठयितुं पर्याप्तं द्वितीयदिनं न आवश्यकं गीताशिक्षणकेन्द्रं सप्ताहे एकदिनं बालकेन्द्रम् एकदिनं वा पाठयतु बालाः प्रतिदिनम् आगन्तुम् इच्छन्ति सप्ताहे एकदिनं घण्टाद्वयम् अथवा एकघण्टां पाठयितुम् अग्रे नागच्छामः तर्हि किञ्चित् चिन्तनीयः विषयः अत्र विद्यमानेषु ये केऽपि प्रशिक्षिताः सन्ति प्रशिक्षणशिबिरे भागं स्वीकृतवन्तः ते कृपया सङ्कल्पं स्वीकुर्वन्तु निश्चयेन वर्षे एकं वा शिबिरं चालयन्तु न तु विद्यालये पाठशाला विद्यार्थिनां नास्ति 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 चालयन्तु तद् भिन्नं परन्तु सामाजिकशिबिरं चालयामः नाम समाजे विद्यमानेभ्यः एतेभ्यः अवगतं वा ते एव अस्माकं कार्यकर्तारः भवन्ति सम्भाषणशिबिरानन्तरं वयं साप्ताहिकमेलनं चालयामः अनन्तरं भाषाप्रवेशवर्गः भाषाबोधनवर्गः अथवा केचन ज्येष्ठाः कार्यकर्तारः आगच्छन्ति अभ्यासवर्गः भवति अनन्तरं भिन्न अत्र कुत्रापि अस्ति तत्र वर्तते अन्तिमपत्रे ब्यानर् मध्ये अस्ति पश्यन्तु कश्चन कार्यकर्ता सम्भाषणशिबिरम् आगतवान् साप्ताहिकमेलनम् आगतवान् अनन्तरं बालकेन्द्रे शिक्षकरूपेण आसीत् प्रशिक्षणं प्राप्तवान् बालकेन्द्रं चालितवान् प्रबोधनवर्गे भागं स्वीकृतवान् अनन्तरं सम्पर्कार्थं गतवान् गोष्ठ्यां भागं स्वीकृतवान् ज्येष्ठानां मेलनम् अभवत् सम्भाषणसन्देशं पठितवान् अनन्तरं प्रशिक्षणवर्गे भागं स्वीकृतवान् सम्भाषणशिबिरं चालितवान् एकवर्षात् पूर्वं सः किमपि मम नाम न जानाति एकवर्षाभ्यन्तरे सम्भाषणशिबिरं चालयितुं शक्नोति अन्तिमं तत्र ब्यानर् वस्त्रफलकम् अस्ति तत्र विद्यते अस्माभिः स्थापितं कथं शक्यते इति पश्यन्तु विद्यालयं गत्वा चैतन्यविद्यालये वा आदित्यविद्यालये पाठयामि इंटर्मीडियेट् जनान् तत् न संस्कृतभारत्याः आशयः समाजे विद्यमानेभ्यः वयं संस्कृतं पाठयामः अतः आन्ध्रप्रदेशे पण्डितानाम् अभावः नास्ति पाण्डित्यस्य अभावः नास्ति जनानाम् आगमनस्य अभावः नास्ति सर्वदा जनाः सिद्धाः अहम् अनुभवेन वदन्नस्मि इदानीमपि अहं वेदिकायां केवलम् उपदेशार्थं न अहम् इदानीमपि पाठयामि ममापि विश्वासः अस्ति एकसप्ताहं मम कृते ददातु नूतनस्थानं प्रेषयतु अहं 200 जनान् प्रेरयामि 20-30 जनाः अवश्यम् आगच्छन्ति किं समाजे तादृशाः न सन्ति वा वयं किञ्चित् कष्टम् अस्माकं गृहे पार्श्वे एव अस्ति उत्थाय चायं पीत्वा अल्पाहारं कृत्वा चायं काफीं पीत्वा गच्छामः 10 जनानां गृहेषु वदामः 5 जनाः आगच्छन्ति अनन्तरदिने अत्र गच्छामः अनन्तरदिने मित्राणि भवन्ति एव सहोद्योगिनः सहछात्राः भवन्ति एव तानपि वदामः किञ्चित् एकसप्ताहपर्यन्तं वयं प्रचारं कुर्मः निश्चयेन आगच्छन्ति परन्तु एतेन माध्यमेन अधिकप्रयोजनं न भवतु अत्रापि स्थापयामः स्मारणार्थं परन्तु फेस् टु फेस् अस्माकं कार्यं मुखतः भवेत् आनन्दः भवेत् गत्वा अहं तेन सह वार्तालापं करोमि सः वदति ఏమిటండి కుదురుతుందా ఇవాళ ఎలా సాధ్యమవుతుందని అప్పుడు మనం అప్పటిదాకా తెలుగులో మాట్లాడుతున్న మనం సంస్కృతంలో చెప్పొచ్చు మమ నామ రమణమూర్తి అహం విద్యాలయే సంస్కృతం పాఠయామి మమ పిత శిక్షకः अस्ति మమ మాతా గృహిణి अस्ति నా 5 వాక్యాలు చూపించండి శ్లోకం మా పఠామः గీతా శ్లోకం నా పఠాం మనకంటే వాళ్ళు బాగా చదువుతారు నిన్న చిన్నపిల్లలు చెప్పలా శ్లోకాలు చెప్పేసి 700 శ్లోకాలు చెప్పేవాళ్ళ సంఖ్య ఎక్కువైపోయింది ఇప్పుడు परन्तु संस्कृत शिक्षणं नास्ति संस्कृत सम्भाषणं नास्ति अतः यदा वयं परस्परं मिलामः प्रत्यक्षं मिलामः तदानीं वक्तुं शक्नुमः संस्कृतेन सम्भाषणं कर्तुं शक्यते एतस्य अभावः आन्ध्रप्रदेशे अस्ति नाम वयं किञ्चित् उत्थाय अन्यग्रामम् अनन्तरं चिन्तयामः न्यूनातिन्यूनं मम वीथ्यां मम प्रदेशे मम पेटा इति वदामः खलु पुरं सत्यनारायणपुरं रामनायणपेटा किमपि एवं भवति तत्र वयं विद्यमानजनेभ्यः वयं वदामः यत्र अहं कार्यं करोमि उदाहरणार्थं मम विद्यालये 156 शिक्षकाः सन्ति सत्यं 156 विद्यापीठे कति शिक्षकाः भवन्ति इतोपि अधिकं
नान् टीचिङ्ग् इतोपि अधिकं जनाः भवन्ति तत्रैव वयं वक्तुं शक्नुमः तत्र निश्चयेन 20-30 जनाः आगच्छन्ति अतः तेभ्यः वयं 10 दिन सम्भाषणशिबिरं पाठयामः यदि अत्र विद्यमानेषु बहुकालात् पूर्वम् अथवा अन्यजनाः बहुकालपूर्वं प्रशिक्षणं प्राप्तवान् इदानीं स्मरणं नास्ति तर्हि प्रान्तस्थले वयं योजनां कुर्मः एकदिनं दिनद्वयं पुनः एकवारं मिलामः परन्तु अस्मिन् दिने सङ्कल्पं स्वीकुर्मः वा आन्ध्रप्रदेशे अस्मिन् वर्षे 500 शिबिराणि सम्पूर्ण आन्ध्रप्रदेशे मिलित्वा शक्यते वा उत्साहः न दृश्यते शक्यते वा एतेन सह पत्रालय संस्कृतं कार्यमस्ति तत्रापि इदानीन्तन चक्रद्वयं भवति फेब्रवरी मासे लिखन्ति आगस्ट् मासे लिखन्ति तत् आहत्य उपसहस्रं 850-900 तत्र सामीप्यम् अस्ति तत्रापि अधिकाः आन्लैन् माध्यमेन लिखन्ति पठन्ति तर्हि तेन द्वारा किं भवति इत्युक्ते अत्र आन्लैन् द्वारा पठामः इति कति जनाः सन्ति आन्लैन् द्वारा पठामः इति पश्यतु सैव समस्या आन्लैन् द्वारा प्रतिदिनम् आगच्छन्ति गृहे स्थित्वा गृहे किमपि कार्यं कुर्वन्तः एतत् किमस्ति अहम् अत्र स्थापयित्वा अपि वार्तालापं कर्तुं शक्नोमि कार्यं कर्तुं शक्नोमि तत्र टेबल् उपरि स्थापयामि अहम् अन्यकार्यं करोमि श्रद्धा नास्ति इति न अनन्यगतिकया इदानीम् अत्र महोदयः अस्ति वेटपालెం का जिल्ला महोदय राममूर्ति महोदय ఏ జిల్లా అండి ప్రకాశం జిల్లా వేటపాలెం నేను చంద్రశేఖర్ గారు ఇద్దరు వెళ్ళాం అధ్యక్ష మహోదయస్య సహాధ్యాయి సంస్కృత అధ్యాపక తస్య గ్రామం గతవంతः सः इदानीं संस्कृतभारत्याः कार्यकर्ता अस्ति पश्यन्तु लघुग्रामः नाम श्रुतवन्तः वा వేటపాలెం అంటే జీడిపప్పు కదా వేటపాలెం అనగానే మనకి బాగా గుర్తొచ్చేది పలాస వేటపాలెం అని జీడిపప్పు ఫేమస్ अतः वयं अहमपि तदेव श्रुतवान् परन्तु गमनानन्तरं ज्ञातं महोदयस्य गृहम् अहं गतवान् चंद्रशेखर महोदय अहं च तत्र गतवन्तः लघु लघु ग्रामः कनिगिरि गतवन्तः करवदि गतवन्तः तत्र विवेकानन्द विद्यालयः पति पत्न्यौ द्वौ अपि उत्साहेन अग्रे आगतवन्तौ वयं कार्यं कुर्मः इति अतः तादृशजनाः नास्ति अमन्त्रम् अक्षरं नास्ति नास्ति मूलम् अनौषधं पुनः एकवारम् उच्चैः अयोग्यः पुरुषः नास्ति तर्हि अन्तिमवाक्यम् अस्माकं हस्ते अस्ति योजकस्तत्र दुर्लभः इदानीं वयं सर्वेपि योजकाः भवामः संयोजकाः भवामः प्रान्ते निश्चितरूपेण पूर्ववैभवं सम्पादयामः बहवः प्रशिक्षिताः सन्ति बहवः संस्कृत अभिमानिनः सन्ति अत्र भारते अहं चिन्तयामि द्वेषः कस्यापि नास्ति यदि केचन कम्युनिस्ट् जनाः वा मार्क्सिस्ट् जनाः वा कांग्रेस् जनाः वेदिकायां संस्कृतविषये विरोधं कुर्वन्ति तेषां गृहे अस्माकम् अपेक्षया निष्ठा भवति तुलसी पूजा भवति गोपूजा भवति सत्यं वा न वा तादृशजनानां गृहेषु अहं गत्वा दृष्टवान् వీళ్ళంతా ఎలా బతికేస్తున్నారు బైకేమో ఇలా చెప్తున్నారని మేము ఒకళ్ళ ఇంటికి వెళ్ళేప్పటికీ అమ్మగారు పూజలు చేస్తున్నారు బ్రహ్మాండంగా అసలు ఆ ఇంట్లో ఈయనేమో బయటికి వచ్చి దేవుడు లేడు అది లేదు వేదాలన్నీ ఉత్తి వివి రామాయణం రంకు అని మొదలెట్టాడు ఏంటని మేమందరం వెళ్ళి చూస్తే అది పరిస్థితి తేషాం గృహే उत्तमनिष्ठा अस्ति अतः अस्माकं भारतीयानां वैशिष्ट्यम् अस्माकं सर्वेषां संस्कृतश्रवणसंस्कारः अस्ति केषामपि विरोधः नास्ति किञ्चित् वयं प्रेरयामः रुचिं प्रदर्शयामः यावत्पर्यन्तं वयं तत्र गत्वा कादम्बरीं वयं वदामः వాళ్ళ జనాల ముందరికి వెళ్ళి ఆసీద శేష నరపతి శిరస్సు సమర్పించి దశాసన పాక్షాసన చతుర్థి మాల మేఖలాయ అంటే బాగుందండి ధన్యవాదాలు నమస్కారం మీకు తాంబూలం ఇస్తాను దండం పెడతానని పంపించేస్తారు प्रातःकाले पंचवादने उत्तिष्ठामि एकघण्टा व्यायामं करोमि 10 इड्ली खादामि उदरबाधा आगच्छति वैद्यसमीपं गच्छामि एतादृशपदानां वाक्यानाम् उपयोगं वयं बहिः कुर्मः कावली समीपे विद्यमान आश्रमे दिनद्वयात्मक सम्मेलनं प्रचलति एवरिकि अर्थं कादंडि वयं तान् न उक्तवन्तः एव समाजे संस्कृत विषये उक्तवन्तः संस्कृतं न उक्तवन्तः अतः आन्ध्रप्रदेशे अवश्यं भविष्यत्काले सुवर्णं दृश्यते सुवर्णकालः इत्येव दृश्यते एतावन्तः वयं सर्वेपि अत्यन्त उत्साहेन श्रद्धया भक्त्या विश्वासेन आगतवन्तः विश्वासः आवश्यकः विश्वासः सम्पदां मूलं तेन योधपतिर्गजः
सिंहो मृगाधिपत्येपि न मृगैः परिवार्यते इति। अतः विश्वासः सम्पदां मूलं, सर्वेषां सम्पदां मूलं विश्वासः अस्ति। विश्वासः भवेत्। केचन जनाः वदन्ति खलु प्रातःकाले उत्थाय ऐ एम् बेस्ट्, ऐ केन् डु एनिथिङ्ग्, एवं करोतु इति 5 विषयाः लिखितवन्तः। वयं वदामः, संस्कृतभारती कार्यकर्ता अहं, संस्कृतं सर्वत्र वदामि, संस्कृतेन सम्भाषणं करोमि, कुत्रापि तेलुगुभाषायां भाषणं कुर्मः, आरम्भे किञ्चित् वा वदामः वयम्। अतः एतदर्थम् अस्माभिः अन्तिम 5 निमेषाः सन्ति। एतदर्थम् अस्माभिः किं करणीयम् इत्युक्ते समयः दातव्यः। किं दातव्यः? कः दातव्यः? केन दातव्यः? अस्माभिः, कार्यकर्तृभिः समयः दातव्यः। भगवता अस्माकं कृते 24 घण्टाः प्रदत्ताः। चिन्तयामः 23 घण्टाः एव इति। భగవంతుడు మనకి 23 గంటలే ఇచ్చాడు అనుకుందాం వ్యక్తిగతంగా. పరంతు 1 గంట కార్యాయ, సంస్కృత కార్యాయ, సంస్కృత మాతుః కార్యం మమ కార్యం. यदि अहम् इच्छामि तर्हि एव संस्कृत कार्यम् अग्रे गच्छति. ह्यः अपि भाषणे आसीत् संस्कृतं विश्वभाषा भवतु इति. विश्वभाषा भवितुं किं करणीयम्? आसने उपविश्य, सुखासने उपविश्य विश्वभाषा भवतु, विश्वभाषा भवतु, विश्वभाषा। मम भाषा संस्कृतं नास्ति। अतः विश्वभाषा भवितुं खण्डभाषा भवितुं, देशस्य भाषा भवितुं, प्रान्तस्य भाषा भवितुं, जनपदस्य भाषा भवितुं, नगरस्य भाषा भवितुं, प्रदेशस्य भाषा भवितुं, वीथ्याः भाषा भवितुं, मम गृहस्य भाषा भवितुं, मम भाषा संस्कृतं भवेत्। यदि मम भाषा संस्कृतम् इति वदामः तर्हि निश्चयेन अस्माकम् एतेभ्यां नेत्राभ्यामेव वयं द्रष्टुं शक्नुमः संस्कृतं व्यवहारभाषारूपेण। केवलम् एतदेव कार्यं न, सम्भाषणपर्यन्तमेव न, सम्भाषणानन्तरं बहूनि कार्याणि सन्ति। अस्माकं दूरगामिलक्ष्यं शास्त्रसंरक्षणमस्ति। योगा, इदानीम् अत्रैव विवेकानन्द योगा सुब्रह्मण्यं महोदयः वर्तते। कति जनाः आगच्छन्ति भोः? 10,000 दीयते वा न वा? पश्यतु, एकमासं यावत् 10,000 रूप्यकाणि योगा क्लास् कृते गच्छन्ति। एक्सेल्, इन्हेल्, टेक्, ब्रीत् इति आङ्ग्लभाषायां वदति। वयं किं वदामः? योगा कस्यां भाषायाम् अस्ति? पठामः, योगः कर्मसु कौशलं, योगेन चित्तस्य पदेन वाचा, श्लोकान् सम्यक् वदामः। परन्तु ते जनाः आगत्य अस्मान् पाठयन्तु, वयम् अमायकः इव तत्र उपविश्य 10,000 15,000 धनं दत्त्वा, कारणं किम्? उदरं वर्धितं, मध्यप्रदेशस्य समस्या अस्ति, अथवा स्नायवः समस्या अस्ति। अरे अस्माकमेव योगः अस्ति, अस्माकमेव आयुर्वेदः अस्ति, अस्माकमेव वेदान्तशास्त्रमस्ति। एतेषां रक्षणम् अस्माकमेव दायित्वमस्ति। मम पुत्रः फिलासफी पठति, परन्तु आङ्ग्ल फिलासफी पठन्नेव अस्माकं प्राचीन वेदान्तशास्त्रं पठेत्। BAMS पठति काचित् बालिका, परन्तु वाग्भटस्य एवमेव सुश्रुता चरकसंहिता, सुश्रुतसंहिता तदपि भवेत्। आयुर्वेदमपि आङ्ग्लभाषायां पठ्यते। अतः आन्ध्रप्रदेशे विद्यमान आयुर्वेदकलाशालासु अपि दीना स्थितिः अस्ति। साक्षात् अहं विजयवाटिकायां वसामि, तत्रैव स्थितिं वदामि। इदानीं कश्चन संस्कृतशिक्षकः नास्ति। किं करणीयं वदतु? अग्रिमकाले एवमेव भवति चेत् किं भवति? आयुर्वेदकलाशालायां संस्कृतं नास्ति इति वदन्ति। ते आङ्ग्लभाषायां पठन्ति। वाट् चरका सेस्, देर् आर् 3 types आफ् वाता पित्त कफ एण्ड् एवं लिखन्ति। अन्यविद्यालयेषु यथा वदन्ति, द पोयिट् वाल्मीकि सेस् इन् रामायणं 6th canto, एवम् आङ्ग्लभाषायां पठन्ति। पठामः, हिन्दीभाषायां पठामः अथवा तेलुगुभाषायां पठामः, नैव। मूलग्रन्थं यावत्पर्यन्तं वयं न पठामः तावत्पर्यन्तं प्रयोजनं नास्ति। अतः तदर्थं तत्र गन्तुम् अस्माकं कार्यमस्ति इतः आरभ्य। एवमेव आन्ध्रप्रदेशे बहुषु विद्यालयेषु महती समस्या अस्ति। सर्वदा संस्कृतशिक्षकाणां ज्वरः एव। अत्रापि बहुभ्यः वार्ता गता, परन्तु अङ्गुलिगणनीयाः एव शिक्षकाः आगताः। आन्ध्रप्रदेशे आरम्भकालतः एषा एव समस्या। आरम्भकालतः विद्यालयेषु शिक्षकाणां विद्या
पाठने श्रद्धा अस्ति परन्तु शाश्वतसमस्यापरिष्करणविषये श्रद्धा नास्ति। एकदिनम् आगच्छतु न आगच्छन्ति, परन्तु दूरवाणीं कृत्वा वदन्ति अथवा वाट्सप् समूहेषु स्थापयन्ति। अतः आन्ध्रप्रदेशे यावत्पर्यन्तं वयं सर्वेपि अग्रे गच्छामः, नाम संस्कृतशिक्षकाणां समस्या एव न। आन्ध्रप्रदेशे विद्यालये एकस्मिन् विद्यालये अपि संस्कृतं नास्ति इत्युक्ते कस्य लज्जावहोऽयं विषयः? ఎవరికండి సిగ్గు? ఓన్లీ సంస్కృతం చదువుకున్న వాళ్ళకేనా? ఆంధ్రప్రదేశ్లో ఉన్న జనాలకి సంబంధించింది కాదా ఇది? परन्तु अतः जनानां मध्ये यावत्पर्यन्तं संस्कृतविषये श्रद्धा न भवति तावत्पर्यन्तं तत्रापि समस्या न गच्छति। बह्वीषु कलाशालासु समस्या अस्ति, शिक्षकाणां नियुक्तिः नास्ति, एतत् सर्वम् एकं। परन्तु वयम् अत्र संस्कृतभारती द्वारा यानि कार्याणि सन्ति, ये कार्यक्रमाः भवन्ति, तेषां विषये श्रद्धां स्वीकुर्मः। प्रतिदिनम् एकघण्टां यावत् अहं ददामि, अथवा सप्ताहे एकघण्टाम् अहं पाठयामि। अहं 10 सुभाषितानि जानामि, 10 गीतानि जानामि, संक्षेपरामायणं जानामि। तपस्वाध्याय निरतं तपस्वी वाग्विदाम्बरं नारदं परिपप्रच्छ इति सम्यक् स्पष्टतया निर्दुष्टं नाम दोषरहितं वक्तुं शक्नोमि। अमरकोशस्य प्रथमकाण्डं जानामि। किं भवान् जानाति? भवतः ज्ञानमस्ति, परन्तु अन्येभ्यः तत् वक्तव्यमेव। अतः आहत्य भूत वर्तमान भविष्यत् विषये भूतकाले तु वैभवम् एव उक्तवान् इति मा चिन्तयन्तु। अपर्याप्तमेव कार्यमासीत्, तथापि वयं कृतवन्तः, सर्वेपि बहवः कृतवन्तः, गृहेषु पाठितवन्तः, संस्कृतभारत्याः आगमनानन्तरं समाजे गतवन्तः, शतशः सहस्रशः जनाः आगतवन्तः, पाठनादिकम् अभवत्, अभ्यासवर्गादिकम् अभवत्, अनन्तरं प्रशिक्षणवर्गादिकम् अभवत्, सहस्रं जनाः शिक्षिताः। तत् भूतकालः। वर्तमानकाले प्रचलति, परन्तु वयं किञ्चित् चिन्तयामः चेत् 50-60% कार्यम् अस्ति। 50% 60% मध्ये एव स्मः, एव इति प्रयोगं कृतवान्। अतः अस्माकं भविष्यत्कालं मनसि चिन्तयित्वा अस्माभिः इदानीं वर्तमाने मया किं करणीयं, समयः दातव्यः। अस्तु नाम गृहमस्ति, पत्नीपुत्रादयः सन्ति, उद्योगः अस्ति, सर्वमस्ति, परन्तु तेन सह 1 घण्टा मम नास्ति, समाजाय एव दद्मः। तेरा वैभव अमर रहे माँ, हम दिन चार रहे या न रहे। अर्पितमेतत् जीवन पुष्पं मातुः तव शुभ पादतले, नान्यो मंत्रो नान्य चिंतनं नान्यद्देशहितार्थिरुते। छावा सिनेमा दृष्टवन्तः वा? सर्वेपि केचन दृष्टवन्तः। पश्यन्तु, सम्भाजीराजस्य विषयम् इदानीम् आधुनिकः आगतम्, अतः सपरिवारं गत्वा बालेभ्यः दर्शयामः। वयं केवलं पश्यामः, नेत्राभ्याम् अश्रूणि आगच्छन्ति, बहु बाधा भवति इति न। अद्यतन जनरेशन् स्तरः अस्ति, तैः अवश्यं ज्ञातव्यं। पाठ्यपुस्तकानां द्वारा न ज्ञायते, प्रयत्नः प्रचलति। अचिरादेव उत्तमपाठ्यपुस्तकानि आगच्छन्ति। सः गजनी मोहम्मद, घोरी मोहम्मद, अल्लाउद्दीन खिल्जी, बख्तियार खिल्जी, औरंगजेब, शाहजहान एवं वदति 25 नामानि विदेशीयानां शत्रूणां नामानि वदति, परन्तु 10 नामानि शिवाजी, राणा प्रताप, झांसी लक्ष्मीबाई, राणी रुद्रमदेवी, नाना साहेब पेशवा, वासुदेव बलवंत फडके, चापेकर सोदराः, अनंत लक्ष्मण कन्हरे, मदनलाल डेंगरा, भगत सिंह, राजगुरु, सुखदेव एवं वदामः चेत् 200-300 जनानां नामानि वक्तव्यानि, ये स्वजीवनम् अर्पितवन्तः। कुत्र अस्ति तादृश अवकाशः? नास्ति। वाल्मीकि, व्यास, भास, कालिदास, बाण, भवभूति एवं बहवः कवयः सन्ति। वयं एकात्मदासूत्रे वदामः, अनिर्दिष्टा वीरा इति एकं पदमस्ति। नाम किम्? 31 श्लोकेषु वयं महावीराणां, पतिव्रतानां, मातृशक्तीनां, महापुरुषाणां नामानि उक्तवन्तः। इतोपि अनिर्दिष्टाः अत्र न उक्ताः तादृशाः जनाः सन्ति, तादृशाः कवयः सन्ति। तान् कथं वा वयं ज्ञातुं शक्नुमः? अतः विदेशीयाः गतवन्तः, परन्तु तेषां मानसिकपुत्राः अत्र सन्ति। तैः रचितपाठ्यपुस्तकानां द्वारा संस्कृतस्य वा
धर्मस्य वा देशस्य विकासः न भवति निश्चयेन प्रगतिः न भवति अस्माकं संस्कृतभारती कार्यकर्तॄणां दायित्वम् अस्ति कर्तव्यम् अस्ति एतत् मम दायित्वं मम कर्तव्यम् अन्यथा इतिहासे क्षमा नास्ति नाम अस्माकं नाम सुवर्णाक्षरैः उल्लेखः भवतु इति न वदामि परन्तु मानव जन्म प्राप्तवान् अहं कृतार्थता भवेत् सार्थकता भवेत् तदर्थम् अहं समयं ददामि संस्कृतभारतीय समयं ददामि किं कर्तव्यं न जानामि निश्चयेन कार्यकर्तारः योजनां करिष्यन्ति स्थाने स्थाने अत्र दिनद्वयं सम्मेलनं कृतवन्तः सम्मेलनमध्ये सायङ्काले 4:30 5:00 समाप्यते वयं स्वस्थानं गच्छामः केवलम् आरम्भाय समारोपस्य कार्यक्रमस्य सम्मेलनस्य समारोपः न तु कार्यस्य समारोपः कार्यस्य आरम्भः भवेत् प्रत्येकं जनः अत्रैव निर्णयं कृत्वा गच्छेत् इति मम सविनय प्रार्थना अहं सर्वान् प्रार्थयामि अहं बालान् पाठयामि इति एका माता वदेत् साक्षात् तत्र माता अस्ति कर्नूलुवालेपालెం अनकापल्लि समीपे अहं सपरिवारं गत्वा अहं दृष्टवान् कियता उत्साहेन पाठयति बालाः लघु बालाः ग्राम अत्यन्तं ग्रामः ఎన్ని ఇళ్ళు ఉంటాయమ్మా మొత్తం గ్రామంలో కలిపి సుమారుగా 100 ఇళ్ళు ఉంటాయి చూడండి కుపేష్ కథం ఆగతవతి సా सर्वेभ्यः मधुरं दापितवती अल्पाहारं दत्तवती सर्वेभ्यः आनन्दः एव आनन्दः क्रीडा अतः अहं सम्भाषणशिबिरं चालयितुं न शक्नोमि परन्तु बालकेन्द्रं चालयति अन्या एका महिला अहम् उपविश्य सुभाषितानि पाठयामि अहं पत्रालये शिक्षणं करोमि एवम् अत्र निर्णयं कुर्वन्तु इति अहं प्रार्थयामि अवगतवन्तः सम्मेलने उत्तमसङ्कल्पं स्वीकुर्मः सर्वेषाम् इदानीम् अवकाशः अस्ति 5-6 घण्टानाम् अवकाशः अस्ति सर्वेषां परिचयं स्वीकुर्मः कार्यकर्तारः सिद्धाः सन्ति योजनां कुर्मः निश्चयेन एकं कार्याणि बहूनि सन्ति तानि सर्वाणि अहं करोमि इति न चिन्तनीयम् एकं कार्यम् अहं स्वीकरोमि मम दायित्वं बालकेन्द्रम् अहं बालकेन्द्रं चालयामि मम सङ्कल्पः राष्ट्रीय स्वयंसेवकसङ्घस्य 100तमजयन्ती सन्दर्भे 100 बालान् अहं मम नाम स्वपरिचयं संस्कृतेन वदन्ति एकः काकः अस्ति काकस्य पिपासा भवति अत्र पश्यति जलं नास्ति तत्र पश्यति जलं नास्ति एवं कथां वदन्ति मम माता देवता इति संस्कृतेन गीतं गायन्ति तादृशानां बालबालिकानां 100 बालबालिकानाम् अहं शिक्षणं ददामि इति अत्र सङ्कल्पं स्वीकुर्मः तदर्थं परमेश्वरः अस्माकं कृते शक्तिं दद्यात् इति प्रार्थयन् वदामः संस्कृतं जयतु भारतम्